अथ श्रीमहागणपतिसहस्रनामस्तोत्रम्। व्यास उवाच। कथं नाम्नां सहस्रं तं गणेश उपदिष्टवान्। शिवदं तन्ममाचक्ष्व लोकानुग्रहतत्पर। ब्रह्मोवाच। देव एवं पुरारातिः पुरत्रयजयोद्यमे। अनर्चनाद्गणेशस्य जातो विघ्नाकुलः किल। मनसा स विनिर्धार्य ददृशे विघ्नकारणात्। महागणपतिं भक्त्या समभ्यर्च्य यथाविधि। विघ्नप्रशमनोपायम् अपृच्छत् अपराजितः। सन्तुष्टः पूजया शम्भोर्महागणपतिः स्वयम्। सर्वविघ्नप्रशमनं सर्वकामफलप्रदम्। ततस्तस्मै स्वकं नाम्नां सहस्रमिदमब्रवीत्। अस्य श्रीमहागणपतिसहस्रनामस्तोत्रमालामन्त्रस्य महागणेश ऋषिः, अनुष्टुप् छन्दः, महागणपतिर्देवता, गं बीजम्, हुं शक्तिः, स्वाहा कीलकम्। चतुर्विधपुरुषार्थसिद्ध्यर्थे जपे विनियोगः। ॐ गां अङ्गुष्ठाभ्यां नमः। ॐ गीं तर्जनीभ्यां नमः। ॐ गूं मध्यमाभ्यां नमः। ॐ गैं अनामिकाभ्यां नमः। ॐ गौं कनिष्ठिकाभ्यां नमः। ॐ गः करतलकरपृष्ठाभ्यां नमः। ॐ गां हृदयाय नमः। ॐ गीं शिरसे स्वाहा। ॐ गूं शिखायै वषट्। ॐ गैं कवचाय हुम्। ॐ गौं नेत्रत्रयाय वौषट्। ॐ गः अस्त्राय फट्। ध्यानम्। हस्तीन्द्राननमिन्दुचूडमरुणच्छायं त्रिनेत्रान्वितम् आश्लिष्टं प्रियया सपद्मकरया स्वाङ्गस्थया सन्ततम्। बीजापूरगदाधनुस्त्रिशिखयुक्चक्राब्जपाशोत्पल व्रीह्यग्रस्वविशालरत्नकलशान् हस्तैर्वहन्तं भजे। गण्डपालीगलद्दानपूरलालसमानसान् द्विरेफान् कर्णतालाभ्यां वारयन्तं मुहुर्मुहुः। कराग्रधृतमाणिक्यकुम्भवक्त्रविनिर्गतैः रत्नवर्षैः प्रीणयन्तं साधकान् मदविह्वलम्। माणिक्यमुकुटोपेतं सर्वाभरणभूषितम्। पञ्चवक्त्रो दशभुजो भालचन्द्रशशिप्रभः। मुण्डमालः सर्पभूषो मुकुटाङ्गदभूषणः। अग्न्यर्कशशिनो भाभिस्तिरस्कुर्वन् दशायुधः। ॐ गणेश्वरो गणक्रीडो गणनाथो गणाधिपः। एकदंष्ट्रो वक्रतुण्डो गजवक्त्रो महोदरः। लम्बोदरो धूम्रवर्णो विकटो विघ्ननायकः। सुमुखो दुर्मुखो बुद्धो विघ्नराजो गजाननः। भीमः प्रमोद आमोदः सुरानन्दो मदोत्कटः। हेरम्बः शम्बरः शम्भुर्लम्बकर्णो महाबलः। नन्दनो लम्पटो भेरुर्मेघनादो गणञ्जयः। विनायको विरूपाक्षो धीरशूरो वरप्रदः। महागणपतिर्बुद्धिः प्रियः क्षिप्रप्रसादनः। रुद्रप्रियो गणाध्यक्ष उमापुत्रो गणाशनः। कुमारगुरुरीशानपुत्रो मूषकवाहनः। सिद्धिः प्रियः सिद्धिपतिः सिद्धः सिद्धिविनायकः। अविघ्नस्तुम्बुरुः सिंहवाहनो मोहिनीप्रियः। कटङ्कटो राजपुत्रः शालकः संमितो मितः। कूष्माण्डसामसम्भूतिर्दुर्जयो दुर्जयो जयः। भूपतिर्भुवनपतिर्भूतानां पतिरव्ययः। विश्वकर्ता विश्वमुखो विश्वरूपो निधिर्घृणिः। कविः कवीनां वृषभो ब्रह्मणां ब्रह्मणस्पतिः। ज्येष्ठराजो निधिपतिर्निधिप्रियपतिप्रियः। हिरण्मयपुरान्तस्थः सूर्यमण्डलमध्यगः। कराहलिध्वस्तसिन्धुः सलिलः पूषदन्तभित्। उमाङ्गकेलिकुतुकी मुक्तिदः कुलपालनः। किरीटी कुण्डलीहारी वनमाली मनोमयः। वैमुख्यः दैत्यश्रीः पादाहतिजितक्षितिः। सद्यो जातः स्वर्णमुञ्जमेखली दुर्निमित्तहृत्। दुःस्वप्नहृत्प्रसगणो गुणीनादप्रतिष्ठितः। सुरूपः सर्वनेत्राधिवासो वीरासनाश्रयः। पीताम्बरः खण्डरदः खण्डेन्दुकृतशेखरः। चित्राङ्गश्यामदशनो भालचन्द्रश्चतुर्भुजः। योगाधिपस्तारकस्थः पुरुषो गजकर्णकः। गणाधिराजो विजयस्थिरो गजपतिध्वजी। देवदेवस्मरप्राणदीपको वायुकीलकः। विपश्चिद्वरदो नादोन्नादभिन्नबलाहकः। वराहरदनो मृत्युञ्जयो व्याघ्रादिनाम्बरः। इच्छाशक्तिधरो देवत्राता दैत्यविमर्दनः। शम्भुवक्त्रोद्भवः शम्भुकोपः शम्भुहास्यभूः। शम्भुतेजाः शिवा शोकहारी गौरी सदावहः। उमाङ्गमलजो गौरी तेजो भूस्वर्धुनी भवः। यज्ञकायो महानादो गिरिवर्ष्मा शुभाननः। सर्वात्मा सर्वदेवात्मा ब्रह्ममूर्धा ककुप्श्रुतिः। ब्रह्माण्डकुम्भसिद्व्योमभालः सत्यशिरोरुहः। जगज्जन्मलयोन्मेषनिमेषोऽग्न्यर्कसोमदृक्। गिरीन्द्रैकरदो धर्मा धर्मेष्टः सामबृंहितः। ग्रहर्क्षदशनो वाणी जिह्वो वासवनासिकः। कुलाचलांसः सोमार्कगण्डो रुद्रशिरोधरः। नदीनदभुजः सर्पाङ्गुलीकस्तारकानखः। भ्रूमध्यसंस्थितकरो ब्रह्मविद्यामदोदकः। व्योमनाभिः श्रीहृदयो मेरुपृष्ठोर्णवोदरः। कुक्षिस्थयक्षगन्धर्वरक्षकिन्नरमानुषः। पृथ्वीकटिसृष्टिलिङ्गः शैलोरुर्दस्रजानुकः। पातालजङ्घो मुनिपात्कालाङ्गुष्ठस्त्रयीतनुः। ज्योतिर्मण्डललाङ्गूलो हृदयालाननिश्चलः। हृत्पद्मकर्णिकाशालिवियत्केलिसरोवरः। सद्भक्तध्याननिगडः पूजावारी निवारितः। प्रतापी कश्यपसुतो गणपो विष्टपीबली। यशस्वी धार्मिकः स्वोजाः प्रथमः प्रथमेश्वरः। चिन्तामणिद्वीपपतिः कल्पद्रुमवनालयः। रत्नमण्डपमध्यस्थो रत्नसिंहासनाश्रयः। तीव्राशिरोधृतपदो ज्वालिनी मौलिलालितः। नन्दानन्दितपीठश्रीर्भोगदो भूषितासनः। सकामदायिनी पीठस्फुरदुर्ग्रासनाश्रयः। तेजोवती शिरोरत्नम् सत्या नित्यावतंसितः। सविघ्ननाशिनी पीठः सर्वशक्त्यम्बुजाश्रयः। लिपिपद्मासनाधारो वह्निधामत्रयाश्रयः। उन्नतप्रपदो गूढगुल्पः संवृतपार्ष्णिकः। पीनजङ्घश्लिष्टजानुस्थूलोरुप्रोन्नमत्कटिः। निम्ननाभिस्थूलकुक्षिः पीनवक्षा बृहद्भुजः। पीनस्कन्धः कम्बुकण्ठो लम्बोष्ठो लम्बनासिकः। भग्नवामरदस्तुङ्गः सव्यदन्तो महाहनुः। ह्रस्वनेत्रत्रयशूर्पकर्णो निबिडमस्तकः। स्तबकाकारकुम्भाग्नो रत्नमौलिर्निरङ्कुशः। सर्पहारकटीसूत्रः सर्पयज्ञोपवीतवान्। सर्पकोटीरकटकः सर्पग्रैवेयकाङ्गदः। सर्पकक्ष्योदराबन्धः सर्पराजोत्तरीयकः। रक्तो रक्ताम्बरधरो रक्तमाल्यविभूषणः। रक्तेक्षणो रक्तकरो रक्तताल्वोष्ठपल्लवः। श्वेतश्वेताम्बरधरः श्वेतमाल्यविभूषणः। श्वेतातपत्ररुचिरः श्वेतचामरवीजितः। सर्वावयवसम्पूर्ण सर्वलक्षणलक्षितः। सर्वाभरणशोभाढ्यः सर्वशोभासमन्वितः। सर्वमङ्गलमाङ्गल्यः सर्वकारणकारणम्। सर्वदैककरः शार्ङ्गी बीजापूरी गदाधरः। इक्षुचापधरः शूली चक्रपाणिः सरोजभृत्। पाशीधृतोत्पलः शाली मञ्जरीभृत्स्वदन्तभृत्। कल्पवल्लीधरो विश्वाभयदैककरो वशी। अक्षमालाधरो ज्ञानमुद्रावान्मुद्गरायुधः। पूर्णपात्रीकम्बुधरो विधृतालिसमुद्गकः। मातुलिङ्गधरश्चूतकलिकाभृत्कुठारवान्। पुष्करस्थस्वर्णघटी पूर्णरत्नाभिवर्षकः। भारती सुन्दरीनाथो विनायकरतिप्रियः। महालक्ष्मी प्रियतमः सिद्धलक्ष्मी मनोरमः। रमा रमेश पूर्वाङ्गो दक्षिणो मा महेश्वरः। महीवराह वामाङ्गो रतिगन्धर्वपश्चिमः। आमोदमोदजननः सप्रमोदप्रमोदनः। समेधितसमृद्धिश्रीरिद्धिसिद्धिप्रवर्तकः। दत्तसौमुख्यसुमुखः कान्तिकन्दलिताश्रयः। मदनावत्याश्रिताङ्घ्रिकृत्तदौ मुख्यदुर्मुखः। विघ्नसम्पल्लवोपघ्नः सर्वोन्निद्रमदद्रवः। विघ्नकृन्निघ्नचरणो द्राविणी शक्तिसत्कृतः। तीव्राप्रसन्ननयनो ज्वालिनी पालितैकदृक्। मोहिनी मोहनो भोगदायिनी कान्तिमण्डितः। कामिनीकान्तवक्त्रश्रीरधिष्ठितवसुन्धरः। वसुन्धरामदोन्नद्धमहाशङ्खनिधिः प्रभुः। नमद्वसुमती मौलिमहापद्मनिधिः प्रभुः। सर्वसद्गुरुसंसेव्यः शोचिष्केशहृदाश्रयः। ईशानमूर्धा देवेन्द्रशिखा पवननन्दनः। अग्रप्रत्यग्रनयनो दिव्यास्त्राणाम् प्रयोगवित्। ऐरावतादि सर्वाशा वाराणावरणप्रियः। वज्राद्यस्त्रपरीवारो गणचण्डसमाश्रयः। जया जयपरीवारो विजया विजयावहः। अजितार्चितपादाब्जो नित्या नित्यावतंसितः। विलासिनीकृतोल्लासः शौण्डी सौन्दर्यमण्डितः। अनन्तानन्दसुखतः सुमङ्गलसुमङ्गलः। इच्छाशक्तिज्ञानशक्तिक्रियाशक्तिर्निषेवितः। सुभगा संश्रितपदो ललिता ललिताश्रयः। कामिनी कामनः कामकामिनी केलिलालितः। सरस्वत्याश्रयो गौरी नन्दनः श्रीनिकेतनः। गुरुगुप्तपदो वाचा सिद्धो वागीश्वरीपतिः। नलिनी कामुको वामा रामो ज्येष्ठा मनोरमः। रौद्रिमुद्रितपादाब्जो हुं बीजस्तुङ्गशक्तिकः। विश्वादिजननत्राणः स्वाहा शक्तिः सकीलकः। अमृताब्धिकृतावासो मदघूर्णितलोचनः। उच्छिष्टगण उच्छिष्ट गणेशो गणनायकः। सार्वकालिकसंसिद्धिर्नित्यसेव्यो दिगम्बरः। अनपायोऽनन्तदृष्टिरप्रमेयो जरामरः। अनाविलो प्रतिरथो ह्यच्युतोऽमृतमक्षरम्। अप्रतर्क्योऽक्षयो जय्यो नाधारो नामयोऽमलः। अमोघसिद्धिरद्वैतमघोरो प्रमिताननः। अनाकारोऽब्धिभूम्यग्निबलघ्नो व्यक्तलक्षणः। आधारपीठ आधार आधाराधेयवर्जितः। आखुकेतन आशापूरक आखुमहारथः। इक्षुसागरमध्यस्थ इक्षुभक्षणलालसः। इक्षुचापातिरेकश्रीरिक्षुचापनिषेवितः। इन्द्रगोपसमानश्रीरिन्द्रनीलसमद्युतिः। इन्दीवरदलश्याम इन्दुमण्डलनिर्मलः। इध्मप्रिय इडाभाग इराधामेन्दिराप्रियः। इक्ष्वाकुविघ्नविध्वंसी इति कर्तव्यतेप्सितः। ईशानमौलिरीशान ईशानसुत ईतिहा। ईशनात्रयकल्पान्त ईहामात्रविवर्जितः। उपेन्द्रगुरुबृन्मौलिरुम्बेरकबलिप्रियः। उन्नतानन उत्तुङ्ग उदारत्रिदशाग्रणीः। ऊर्जस्वानूष्मलपद ऊहापोहदुरासदः। ऋग्यजुस्सामसम्भूतिर्ऋद्धिः सिद्धिप्रदायकः। ऋजसित्यैकसुलभऋणत्रयविमोचकः। लुप्तविघ्नस्वभक्तानाम् लुप्तशक्तिः सुरद्विषाम्। लुप्तश्रीर्विमुखार्चानाम् लूता विस्फोटनाशनः। एकारपीठमध्यस्थ एकपादकृतासनः। एजिताखिलदैत्यश्रीरेधिताखिलसंश्रयः। ऐश्वर्यनिधिरैश्वर्यमैहिकामुष्मिकप्रदः। ऐरं मदसमोन्मेष ऐरावतनिभाननः। ओङ्कारवाच्य ओङ्कार ओजस्वानोषधीपतिः। औदार्यनिधिरौद्धत्य धुर्य औन्नत्यनिस्वनः। अङ्कुशः सुरनागानामङ्कुशः सुरविद्विषाम्। असमस्तविसर्गान्तपदेषु परिकीर्तितः। कमण्डलुधरः कल्पकवर्दीकलभाननः। कर्मसाक्षी कर्मकर्ता कर्मा कर्मफलप्रदः। कदम्बगोलकाकारः कूष्माण्डगणनायकः। कारुण्यदेहः कपिलः कथकः कटिसूत्रभृत्। खर्वः खड्गप्रियः खड्गकान्तान्तस्थकनिर्मलः। खल्वाटशृङ्गनिलयः खड्वाङ्गी खदुरासदः। गुणाढ्यो गहनोगस्थो गद्यपद्यसुधार्णवः। गद्यगानप्रियो गर्जो गीतगीर्वाणपूर्वजः। गुह्याचाररतो गुह्यो गुह्यागमनिरूपितः। गुहाशयो गुहाब्धिस्थो गुरुगम्यो गुरोर्गुरुः। घण्टाघर्घरिकामाली घटकुम्भो घटोदरः। चण्डश्चण्डेश्वरसुहृच्चण्डीशचण्डविक्रमः। चराचरपतिश्चिन्तामणिचर्वणलालसः। छन्दश्छन्दो वपुश्छन्दो दुर्लक्ष्यच्छन्दविग्रहः। जगद्योनिर्जगत्साक्षी जगदीशो जगन्मयः। जपो जपपरो जप्यो जिह्वा सिंहासनप्रभुः। झलज्झलोल्लसद्दानझङ्गारिभ्रमराकुलः। टङ्कारस्फारसम्रावष्टङ्गारिमणिनूपुरः। ठद्वयी पल्लवान्तस्थ सर्वमन्त्रैकसिद्धिदः। डिण्डिमुण्डो डागिनीशो डामरो डिण्डिमप्रियः। ढक्कानिनादमुदितो ढौको डुण्डिविनायकः। तत्त्वानाम् परमम् तत्त्वम् तत्त्वम् पदनिरूपितः। तारकान्तरसंस्थानस्तारकस्तारकान्तकः। स्थानुस्थानुः प्रियस्थाता स्थावरम् जङ्गमम् जगत्। दक्षयज्ञप्रमथनो दाता दानवमोहनः। दयावान् दिव्यविभवो दण्डभृद्दण्डनायकः। दन्तप्रभिन्नाभ्रमालो दैत्यवारणदारणः। दंष्ट्रालग्नद्विपघटो देवार्थमृगजागृतिः। धनधान्यपतिर्धन्यो धनदो धरणीधरः। ध्यानैकप्रकटो ध्येयो ध्यानम् ध्यानपरायणः। नन्द्यो नन्दिप्रियो नादो नादमध्यप्रतिष्ठितः। निष्कलो निर्मलो नित्यो नित्यानित्यो निरामयः। परं व्योम परं धाम परमात्मा परं पदम्। परात्परः पशुपतिः पशुपाशविमोचकः। पूर्णानन्दः परानन्दः पुराणपुरुषोत्तमः। पद्मप्रसन्ननयनः प्रणताज्ञानमोचनः। प्रमाणप्रत्ययातीतः प्रणतार्तिनिवारणः। फलहस्तः फणिपतिः फेत्कारः पाणितप्रियः। बाणार्चिताङ्घ्रियुगलो बालकेलिकुतूहली। ब्रह्म ब्रह्मार्चितपदो ब्रह्मचारी बृहस्पतिः। बृहत्तरो ब्रह्मपरो ब्रह्मण्यो ब्रह्मवित्प्रियः। बृहन्नादार्घ्यचीत्कारो ब्रह्माण्डावलिमेखलः। भ्रूक्षेपदत्तलक्ष्मीको भर्गो भद्रो भयावहः। भगवान् भक्तिसुलभो भूतिदो भूतिभूषणः। भव्यो भूतालयो भोगदाता भ्रूमध्यगोचरः। मन्त्रो मन्त्रपतिर्मन्त्री मदमत्तमनोरमः। मेखलावान् मन्दगतिर्मतिमत्कमलेक्षणः। महाबलो महावीर्यो महाप्राणो महामनाः। यज्ञो यज्ञपतिर्यज्ञगोप्ता यज्ञफलप्रदः। यशस्करो योगगम्यो याज्ञिको याजकप्रियः। रसो रसप्रियो रस्यो रञ्जको रावणार्चितः। रक्षो रक्षाकरो रत्नगर्भो राज्यसुखप्रदः। लक्ष्यं लक्ष्यप्रदो लक्ष्यो लयस्थो लड्डुकप्रियः। लाणप्रियो लास्यपरो लाभकृल्लोकविश्रुतः। वरेण्यो वह्निवदनो वन्द्यो वेदान्तगोचरः। विकर्ता विश्वतश्चक्षुर्विधाता विश्वतोमुखः। वामदेवो विश्वनेता वज्रिवज्रनिवारणः। विश्वबन्धनविष्कम्भाधारो विश्वेश्वरप्रभुः। शब्दब्रह्मसमप्राप्य शम्भुशक्तिर्गणेश्वरः। शास्ता शिखाग्रनिलयः शरण्यः शिखरीश्वरः। षड्ऋतुर्कुसुमस्रग्वी षडाधारः षडक्षरः। संसारवैद्यः सर्वज्ञः सर्वभेषजभेषजम्। सृष्टिस्थितिलयक्रीडः सुरकुञ्जरभेदनः। सिन्दूरितमहाकुम्भः सदसद्व्यक्तिदायकः। साक्षी समुद्रमथनः स्वसंवेद्यः स्वदक्षिणः। स्वतन्त्रः सत्यसङ्कल्पः सामगानरतः सुखी। हंसो हस्तिपिशाचीशो हवनं हव्यकव्यभुक्। हव्यो हुतप्रियो हर्षो हृल्लेखा मन्त्रमध्यकः। क्षेत्राधिपः क्षमा भर्ता क्षमा परपरायणः। क्षिप्रक्षेमकरः क्षेमानन्दः क्षोणीसुरद्रुमः। धर्मप्रदोऽर्थदः कामदाता सौभाग्यवर्धनः। विद्याप्रदो विभवदो भुक्तिमुक्तिफलप्रदः। आभिरूप्यकरो वीरश्रीप्रदो विजयप्रदः। सर्ववश्यकरो गर्भदोषः पुत्रपौत्रदः। मेधादः कीर्तिदः शोकहारी दौर्भाग्यनाशनः। प्रतिवादिमुखस्तम्भो रुष्टचित्तप्रसादनः। पराभिचारशमनो दुःखभञ्जनकारकः। लवस्तृतिकलाकाष्ठानिमेषस्तत्परक्षणः। घटीमुहूर्तः प्रहरो दिवानक्तमहर्निशम्। पक्षो मासोऽयनं वर्षं युगं कल्पो महालयः। राशिस्तारास्थितिर्योगो वारः कर्णमंशकम्। लग्नं होरा कालचक्रं मेरुः सप्तर्षयो ध्रुवः। राहुर्मन्दः कविर्जीवो बुधो भौमः शशीरविः। कालः सृष्टिस्थितिर्विश्वं स्थावरं जङ्गमं च यत्। भूरापोऽग्निर्मरुद्व्योमाहङ्कृतिः प्रकृतिः पुमान्। ब्रह्मा विष्णुः शिवो रुद्र ईशः शक्तिः सदाशिवः। त्रिदशाः पितरः सिद्धा यक्षा रक्षांसि किन्नराः। साध्या विद्याधरा भूता मनुष्याः पशवः खगाः। समुद्राः सरितः शैला भूतं भव्यं भवोद्भवः। साङ्ख्यं पातञ्जलं योगं पुराणानि श्रुतिस्मृतिः। वेदाङ्गानि सदाचारो मीमांसा न्यायविस्तरः। आयुर्वेदो धनुर्वेदो गान्धर्वं काव्यनाटकम्। वैखानसं भागवतं सात्वतं पाञ्चरात्रकम्। शैवं पाशुपतं कालामुखं भैरवशासनम्। शाक्तं वैनायकं सौरं जैनमार्हतसंहिता। सतसद्व्यक्तमव्यक्तं सचेतनमचेतनम्। बन्धो मोक्षः सुखं भोगो योगः सत्यमनुर्महान्। स्वस्ति हुं फट् स्वधा स्वाहा श्रौषड्वौषड्वषन्नमः। ज्ञानं विज्ञानमानन्दो बोधः संविच्छमो यमः। एक एकाक्षराधार एकाक्षरपरायणः। एकाग्रधीरेकवीर एकोनेकस्वरूपधृक्। द्विरूपो द्विभुजोऽध्यक्षो द्विरदो द्विपरक्षकः। द्वैमातुरो द्विवदनो द्वन्द्वातीतो द्वयादिकः। त्रिधामात्रिकरस्त्रेता त्रिवर्गफलदायकः। त्रिगुणात्मा त्रिलोकादिस्त्रिशक्तिशस्त्रिलोचनः। चतुर्बाहुश्चतुर्दन्तश्चतुरात्मा चतुर्मुखः। चतुर्विधो वायमयश्चतुर्वर्णाश्रमाश्रयः। चतुर्विधवचो वृत्तिपरिवृत्तिप्रवर्तकः। चतुर्थी पूजनप्रीतश्चतुर्थीतिथि सम्भवः। पञ्चाक्षरात्मा पञ्चात्मा पञ्चास्यः पञ्चकृत्यकृत्। पञ्चाधारः पञ्चवर्णः पञ्चाक्षरपरायणः। पञ्चदालः पञ्चकरः पञ्चप्रणवभावितः। पञ्चब्रह्ममयस्फूर्तिः पञ्चावरणवारितः। पञ्चभक्षः प्रियः पञ्चबाणः पञ्चशिवात्मकः। षट्कोणपीठः षट्चक्रधामा षट्ग्रन्थिभेदकः। षडध्वध्वान्तविध्वंसी षडङ्गुलमहाहृदः। षण्मुखः षण्मुखभ्राता षट्शक्तिपरिवारितः। षड्वैरिवर्गविध्वंसी षडूर्मिभयभञ्जनः। षट्तर्कदूरः षट्कर्मनिरतः षड्रसाश्रयः। सप्तपादालचरणः सप्तद्वीपोरुमण्डलः। सप्तस्वर्लोकमुकुटः सप्तसप्तिवरप्रदः। सप्ताङ्गराज्यसुखदः सप्तर्षिगणमण्डितः। सप्तच्छन्दोनिधिः सप्तहोता सप्तस्वराश्रयः। सप्ताब्धिकेलिकासारः सप्तमातृनिषेवितः। सप्तच्छन्दो मोदमदः सप्तच्छन्दो मखप्रभुः। अष्टमूर्तिध्येयमूर्तिरष्टप्रकृतिकारणम्। अष्टाङ्गयोगफलभूरष्टपत्राम्बुजासनः। अष्टशक्तिसमृद्धिः श्रीरष्टैश्वर्यप्रदायकः। अष्टपीठोपपीठः श्रीरष्टमातृसमावृतः। अष्टभैरवसेव्योऽष्टवसुवन्द्योऽष्टमूर्तिभृत्। अष्टचक्रस्फुरन्मूर्तिरष्टद्रव्यहविप्रियः। नवनागासनाध्यासी नवनिध्यनुशासिता। नवद्वारपुराधारो नवधारणिकेतनः। नवनारायणस्तुत्यो नवदुर्गानिषेवितः। नवनाथ महानाथो नवनागविभूषणः। नवरत्नविचित्राङ्गो नवशक्तिशिरोधृतः। दशात्मको दशभुजो दशदिक्पतिवन्दितः। दशाध्यायो दशप्राणो दशेन्द्रियनियामकः। दशाक्षरमहामन्त्रो दशाशाव्यापि विग्रहः। एकादशादिभिरुद्रैः स्तुत एकादशाक्षरः। द्वादशोद्दण्डदोर्दण्डो द्वादशान्तनिकेतनः। त्रयोदशभिदा भिन्न विश्वे देवाधिदैवतम्। चतुर्दशेन्द्रवरदश्चतुर्दशमनुः प्रभुः। चतुर्दशादिविद्याढ्यश्चतुर्दश जगत्प्रभुः। साम पञ्चदशः पञ्चदशी शीतांशु निर्मलः। षोडशाधारनिलयः षोडशस्वरमातृकः। षोडशान्तपदावासः षोडशेन्दुकलात्मकः। कला सप्तदशी सप्तदशः सप्तदशाक्षरः। अष्टादशद्वीपपतिरष्टादशपुराणकृत्। अष्टादशौषधी सृष्टिरष्टादशविधिस्मृतः। अष्टादशलिपिव्यष्टिसमष्टिज्ञानकोविदः। एकविंशः पुमानेकविंशत्यङ्गुलिपल्लवः। चतुर्विंशतितत्त्वात्मा पञ्चविंशाख्यपूरुषः। सप्तविंशतितारेशः सप्तविंशतियोगकृत्। द्वात्रिंशद्भैरवादीशश्चतुर्त्रिंशन्महाक्रतः। षट्त्रिंशत्तत्त्वसम्भोतिरष्टात्रिंशत्कलात्मकः। नमदेकोनपञ्चाशन्मरुद्वर्गनिरर्गलः। पञ्चाशदक्षरश्रेणी पञ्चाशद्रुद्रविग्रहः। पञ्चाशद्विष्णुशक्तीशः पञ्चाशन्मातृकालयः। द्विपञ्चाशद्वपुश्रेणी त्रिषष्ट्यक्षरसंश्रयः। चतुष्षष्ट्यर्णनिर्णेता चतुष्षष्टिकलानिधिः। चतुष्षष्टिमहासिद्धयोगिनी वृन्दवन्दितः। अष्टषष्टिमहातीर्थक्षेत्रभैरवभावनः। चतुर्नवतिमन्त्रात्मा षण्णवत्यधिकप्रभुः। शतानन्दः शतधृतिः शतपत्रायते क्षणः। शतानीकः शतमखः शतधारावरायुधः। सहस्रपत्रनिलयः सहस्रफणभूषणः। सहस्रशीर्षा पुरुषः सहस्राक्षः सहस्रपात्। सहस्रनाम संस्तुत्यः सहस्राक्षबलापहः। दशसाहस्रफणिभृत्फणिराजकृतासनः। अष्टाशीतिसहस्राद्यमहर्षिस्तोत्रयन्त्रितः। लक्षाधीशप्रियाधारो लक्षाधारमनोमयः। चतुर्लक्षजपप्रीतश्चतुर्लक्षप्रकाशकः। चतुरशीतिलक्षाणाम् जीवानाम् देहसंस्थितः। कोटिसूर्यप्रतीकाशः कोटिचन्द्रांशु निर्मलः। शिवा भवाद्यष्टकोटिविनायकधुरन्धरः। सप्तकोटिमहामन्त्रमन्त्रितावयवद्युतिः। त्रयस्त्रिंशत्कोटिसुरश्रेणी प्रणतपादुकः। अनन्तनामानन्तश्रीरनन्तानन्दसौख्यदः। इति वैनायकम् नाम्नाम् सहस्रमिदमीरितम्। इदम् ब्राह्मे मुहूर्ते यः पठति प्रत्यहम् नरः। करस्थम् तस्य सकलम् ऐहिकामुष्मिकम् सुखम्। आयुरारोग्यमैश्वर्यम् धैर्यम् शौर्यम् बलम् यशः। मेधा प्रज्ञा धृतिः कान्तिः सौभाग्यमतिरूपता। सत्यम् दया क्षमा शान्तिर्दाक्षिण्यम् धर्मशीलता। जगत्संयमनम् विश्वसंवादो वादपाटवम्। सभापाण्डित्यमौदार्यम् गाम्भीर्यम् ब्रह्मवर्चसम्। औन्नत्यम् च कुलम् शीलम् प्रतापो वीर्यमार्यता। ज्ञानम् विज्ञानमास्तिक्यम् धैर्यम् विश्वादिशायिता। धनधान्याभिवृद्धिश्च सकृदस्य जपाद्भवेत्। वश्यम् चतुर्विधम् नृणाम् जपादस्य प्रजायते।